वाल्मीकीय रामायणं वालकांडं अथ द्वात्रिंशः सर्गः। ब्रह्म योनिर् महानासित् कुशो नामा महातपः अक्लिष्टस्व्रतधर्मज्ञ सज्जन प्रतिपूजकः स महात्मा कुलीनायां युक्तायां सुमहावलान् वैदर्भ्यां जनयामास चतुरः सदृशान् सुतान् कुसाम्बं कुशनाभं च असुत्तरजसं वसुं दीप्तियुक्तान् महोत्साहान् क्षेत्रधर्मचिकीर्षया तानुवाच कुशः पुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियतां पालनं पुत्रा धर्मं प्राप्स्यथ पुष्कलं कुशस्य वचनं श्रुत्वा चत्वारो लोकसोत्तमः निवेशं चक्रिरे सर्वे पुराणां निर्वरास्तदा कुसाम्बस्तु महातेजः कौसाम्बीमकरोत्पुरीं कुशनाभस्तु धर्मात्मा पूरं चक्रे महोदयम् असुरतरजसो नाम धर्मारण्यं महामतिः चक्रे पुरवरं राजा वशु नाम गिरिब्रजम् एषा वशुमती नाम वसोस्तस्य महात्मनः एते शैलवरः पञ्च प्रकाशन्ते समन्ततः सुमागधी नदी रम्या माघधान् विश्रुताययो पञ्चानां शैलमुख्यानां मध्येमालेव शोभते शैषा हि माघधी राम वसोस्तस्य महात्मनः पूर्वाभिचरिता राम सुक्षेत्रा सस्यमालिनी कुशनाभस्तु राजर्षिः कन्या सतमनुत्तमं जनयामास धर्मात्मा घृताच्यां रघुनन्दन तास्तु यौवनशालिन्यो रूपवत्यः स्वलङ्कृतः उद्यानभूमिमागम्य प्रावृषीव सतहृदः गायन्त्यो नृत्यमानश्च वादयन्त्यस्तु राघव आमोदं परमं जग्मुर्वराभरणभूषितः अथ ताश्चारु सर्वाङ्ग्यो रूपेण प्रतिमा भुवि उद्यानभूमिमागम्य तारा इव घनान्तरे तः सर्वा गुणसम्पन्ना रूप यौवनसंयुतः दृष्ट्वा सर्वात्मको वायु हृदं वचनमब्रवीत् अहं वः कामये सर्वा भार्यां मम भविष्यथ मानुषस्तज्यतां भावो दीर्घमायुरवाप्सथ चलं हि यौवनं नित्यं मानुष्येषु विशेषतः अक्षयं यौवनं प्राप्ता अमार्यश्च भविष्यथ तस्य तद्वचनं श्रुत्वा वायोरक्लिष्टकर्मणः अपाहास्य ततो वाक्यं कन्या सतमथाब्रवीत् अन्तश्चरसि भूतानां सर्वेषां सुरसत्तमा प्रभावज्ञाश्च ते सर्वः किमर्थमवमन्यसे कुशनाभसुता देव समस्ताः सुरसत्तमा स्थानाच्यावयितुं देवं रक्षामस्तु तपो वयं मा भूत्स कालो दुर्मेदः पितरं सत्यवादिनम् अवमन्य स्वधर्मेण स्वयं वरमुपास्महे पिता हि प्रभुरस्माकं दैवतं परमं च सः यस्य नो दास्यति पिता स नो भर्ता भविष्यति तासां तु वचनं श्रुत्वा हरिः परमकोपनः प्रविश्य सर्वगात्राणि बभञ्ज भगवान् प्रभुः अरत्नीमात्रा कृतयो भग्नगात्रा भयार्दितः तः कन्या वायुना भग्ना बिभिर्सुर्निपते गृहं प्रविश्य च सुसभ्रान्तः सलज्जः शास्त्रलोचनः स च तादयिता भग्नः कन्यः परमशोभनः दृष्ट्वा दीनास्तदा राजा सभ्रान्त इदमब्रवीत् किमिदं कथ्यतां पुत्र्यः को धर्ममवमन्यते कुब्जा केन कृतः सर्वाश्चेष्टन्त्यो नाभिभासत एवं राजा विनिश्वस्य समाधिं संदधे ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये वालकाण्डे द्वात्रिंशः सर्गः।